ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। स्थाने हृषीकेश तव प्रकीर्त्या जगत् प्रहस्यत् यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः। सर्वतः पाणिपादं सर्वतोक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुषा सिता रमणोरणीयां समुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपमादित्यवर्णः तमसः परस्तात्। ऊर्ध्वमूलमगः शाकमश्वत्वं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं ह्यदि सन्निविष्टो मत्तः स्मृतिज्ञानमुपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेद विदेव चाहम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजने प्रियसोऽसि मे।